හොරකපුවන් පසුපස ගිය කාලය අවසන්. ඔබට යම් ස්ත්‍රියක් හෝ පුරුෂයෙක් ඔබ වෙතට ආකර්ෂණය කර ගැනීමට අවශ්‍ය නම් අප හඳුන්වා දෙන මෙම ස්වාශී සුවඳ විලවුන් එක්වරක් භාවිතා කර බලන්න. වසර 1500ක් පැරණි ඉතා රහසිගත වශී මන්ත්‍රයක් 1008 වාරයක් ජීවම් කර ලබා දෙන මෙම ස්වාශී සුවඳ විලවුන් ඔබට ආකර්ෂණය කර ගැනීමට අවශ්‍ය අයගේ නමට ජීවම් කර ලබා ගැනීමට හැක. මෙම නිෂ්පාදන ඉතා සීමිත ප්‍රමාණයක් පමණක් පවතින බැවින් ඔබගේ ඇනවුම දැන්ම ලබා දෙන්න. 074යි 022යි 0600. प्रातरिन्द्रगुं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विना प्रातर्भगं पूषणं ब्रह्मणस्पतिं प्रातः सोमं मुतरुद्रगुं भुवेम प्रातर्जितं भगमुग्रगुं भुवेम वयं पुत्रमदितेर्यो विधत्ता आर्तश्चित्यं मन्यमानस्तुरश्चिद्राजा चित्यं भगं वक्षीत्याह भगः प्रणेतर्भगसत्यरागो भगेमाधियमुदवदन्नः भगः प्रणो जनयगो विरश्वैर्भगः प्रणृविन्नृवन्तः स्याम उतेदानी भगवन्तः स्यामोत प्रवित्व उत मध्ये अङ्गाः उतोदिता मघवन् सूर्यस्य वयं देवनागुं सुमतौ स्याम भग एव भगवागुम् अस्तु देवास्तेन वयं भगवन्तः स्याम तं त्वा भग सर्व इच्छो हवीमिसनो भग पूरयेता भवेह समद्वरायोषचो नमन्तदधिग्रावे वसुचये पदाय अर्वाचीनं वसुविदं भगन्नो रतमिवाश्वावाचिन आवहन्तु अश्वावती गोमती न उषासो वीरवती सदमुच्चन्तु भद्राः घृतं दुहाना विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदा नः यो मा आग्ने भागिनगुं सन्तमता भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु. ॐ शान्ति शान्ति शान्तिः. प्रातरिन्द्रगुं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विना प्रातर्भगं पूषणं ब्रह्मणस्पतिं प्रातः सोमं मुतरुद्रगुं भुवेम प्रातर्जितं भगमुग्रगुं भुवेम वयं पुत्रमदितेर्यो विधत्ता आर्तश्चित्यं मन्यमानस्तुरश्चिद्राजा चित्यं भगं वक्षीत्याह भगः प्रणेतर्भगसत्यरागो भगेमाधियमुदवदन्नः भगः प्रणो जनयगो विरश्वैर्भगः प्रणृविन्नृवन्तः स्याम उतेदानी भगवन्तः स्यामोत प्रवित्व उत मध्ये अङ्गाः उतोदिता मघवन् सूर्यस्य वयं देवनागुं सुमतौ स्याम भग एव भगवागुम् अस्तु देवास्तेन वयं भगवन्तः स्याम तं त्वा भग सर्व इच्छो हवीमिसनो भग पूरयेता भवेह समद्वरायोषचो नमन्तदधिग्रावे वसुचये पदाय अर्वाचीनं वसुविदं भगन्नो रतमिवाश्वावाचिन आवहन्तु अश्वावती गोमती न उषासो वीरवती सदमुच्चन्तु भद्राः घृतं दुहाना
विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदा नः यो मा अग्ने भागिनगुं सन्तमता भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु ॐ शान्ति शान्ति शान्तिः प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विना प्रातर्भगं पूषणं ब्रह्मणस्पतिं प्रातः सोमं मुतरुद्रगुं भुवेम प्रातर्जितं भगमुग्रगुं भुवेम वयं पुत्रमदितेर्यो विधत्ता आर्द्रश्चित्यं मन्यमानस्तुरश्चिद्राजा चित्यं भगं भक्षीत्याह भगः प्रणेतर्भग सत्यरागो भगेमा धियमुदवदन्नः भगः प्रणो जनयगो विरश्वैर्भगः प्रणृविन्नृवन्तः स्याम उतेदानी भगवन्तः स्यामोत प्रवित्व उत मध्ये अङ्गाः कुतोदिता मघवन् सूर्यस्य वयं देवनागुं सुमतौ स्याम भग एव भगवागुन् अस्तु देवास्तेन वयं भगवन्तः स्याम तं त्वा भग सर्व इज्जो हवीमि स नो भग पूरयेत भवेह समद्वरायोषचो नमन्तदजिग्रावे वसुचये पदाय अर्वाचीनं वसुविदं भगन्नो रतमिवाश्वावाचिन आवहन्तु अश्वावती गोमती न उषासो वीरवती सदमुच्चन्तु भद्राः घृतं दुहाना विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदा नः यो मा अग्ने भागिनगुं सन्तमता भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु ॐ शान्ति शान्ति शान्तिः प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विना प्रातर्भगं पूषणं ब्रह्मणस्पतिं प्रातः सोमं मुतरुद्रगुं भुवेम प्रातर्जितं भगमुग्रगुं भुवेम वयं पुत्रमदितेर्यो विधत्ता आर्द्रश्चित्यं मन्यमानस्तुरश्चिद्राजा चित्यं भगं भक्षीत्याह भगः प्रणेतर्भग सत्यरागो भगेमा धियमुदवदन्नः भगः प्रणो जनयगो विरश्वैर्भगः प्रणृविन्नृवन्तः स्याम उतेदानी भगवन्तः स्यामोत प्रवित्व उत मध्ये अङ्गाः कुतोदिता मघवन् सूर्यस्य वयं देवनागुं सुमतौ स्याम भग एव भगवागुन् अस्तु देवास्तेन वयं भगवन्तः स्याम तं त्वा भग सर्व इज्जो हवीमि स नो भग पूरयेत भवेह समद्वरायोषचो नमन्तदजिग्रावे वसुचये पदाय अर्वाचीनं वसुविदं भगन्नो रतमिवाश्वावाचिन आवहन्तु अश्वावती गोमती न उषासो वीरवती सदमुच्चन्तु भद्राः घृतं दुहाना विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदा नः यो मा अग्ने भागिनगुं सन्तमता भागं चिकीर्षति
अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। ॐ शान्ति शान्ति शान्तिः। प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विनाः प्रातर्भगं पूषणं ब्रह्मणस्पतिं प्रातः सोमं मुतरुद्रगुं भुवेम प्रातर्जितं भगमुग्रगुं भुवेम वयं पुत्रमदितेर्यो विधर्ता आर्द्रश्चित्यं मन्यमानस्तुरश्चिद्राजा चित्यं भगं वक्षीत्याह भगप्रणेतर्भगसत्यरागो भगेमाधियमुदवदन्नः भगप्रणो जनयगो विरश्वैर्भगप्रणृविन्नृवन्तस्याम उतेदानी भगवन्तस्यामोत प्रवित्व उत मध्ये अङ्ग्राः कुतोदिता भगवन् सूर्यस्य वयं देवनागुं सुमतौ स्याम भग एव भगवागुन् अस्तु देवास्तेन वयं भगवन्तः स्याम तं त्वा भग सर्व इज्जो हवीमि स नो भग पूरयेत भवेह समद्वरायोषजो नमन्तदरिग्रावे वसुचये पदाय अर्वाचीनं वसुविदं भगन्नो रतमिवाश्वावाचिन आवहन्तु अश्वावती गोमतीर्न उषासो वीरवतीः सदमुच्चन्तु भद्राः घृतं दुहाना विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदानः व्योमा अग्ने भागिनगुं सन्तमता भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। ॐ शान्ति शान्ति शान्तिः। प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विनाः प्रातर्भगं पूषणं ब्रह्मणस्पतिं प्रातः सोमं मुतरुद्रगुं भुवेम प्रातर्जितं भगमुग्रगुं भुवेम वयं पुत्रमदितेर्यो विधर्ता आर्द्रश्चित्यं मन्यमानस्तुरश्चिद्राजा चित्यं भगं वक्षीत्याह भगप्रणेतर्भगसत्यरागो भगेमाधियमुदवदन्नः भगप्रणो जनयगो विरश्वैर्भगप्रणृविन्नृवन्तस्याम उतेदानी भगवन्तस्यामोत प्रवित्व उत मध्ये अङ्ग्राः कुतोदिता भगवन् सूर्यस्य वयं देवनागुं सुमतौ स्याम भग एव भगवागुन् अस्तु देवास्तेन वयं भगवन्तः स्याम तं त्वा भग सर्व इज्जो हवीमि स नो भग पूरयेत भवेह समद्वरायोषजो नमन्तदरिग्रावे वसुचये पदाय अर्वाचीनं वसुविदं भगन्नो रतमिवाश्वावाचिन आवहन्तु अश्वावती गोमतीर्न उषासो वीरवतीः सदमुच्चन्तु भद्राः घृतं दुहाना विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदानः व्योमा अग्ने भागिनगुं सन्तमता भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। ॐ शान्ति शान्ति शान्तिः।
प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विनाः प्रातर्भगं पूषणं ब्रह्मणस्पतिं प्रातः सोमं मुतरुद्रगुं भुवेम प्रातर्जितं भगमुग्रगुं भुवेम वयं पुत्रमदितेर्यो विधर्ता आर्तश्चित्यं मन्यमानस्तुरश्चिद्राजा चित्यं भगं वक्षीत्याह भगः प्रणेतर्भगसत्यरागो भगेमाधियमुदवदन्नः भगः प्रणो जनयगो विरश्वैर्भगः प्रणृविन्नृवन्तः स्याम उतेदानी भगवन्तः स्यामोत प्रवित्व उत मध्ये अङ्ग्राः कुतोदिता भगवन् सूर्यस्य वयं देवनागुं सुमतौ स्याम भग एव भगवागुन् अस्तु देवास्तेन वयं भगवन्तः स्याम तं त्वा भग सर्व इज्जो हवीमि स नो भग पूरयेता भवेह समद्वरायोषजो नमन्तदधिग्रावे वसुचये पदाय अर्वाचीनं वसुविदं भगन्नो रतमिवाश्वावाजिन आवहन्तु अश्वावती गोमतीर्न उषासो वीरवतीः सदमुच्चन्तु भद्राः घृतं दुहाना विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदा नः व्योमा आग्ने भागिनगुं सन्तमता भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु ॐ शान्ति शान्ति शान्तिः प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विनाः प्रातर्भगं पूषणं ब्रह्मणस्पतिं प्रातः सोमं मुतरुद्रगुं भुवेम प्रातर्जितं भगमुग्रगुं भुवेम वयं पुत्रमदितेर्यो विधर्ता आर्तश्चित्यं मन्यमानस्तुरश्चिद्राजा चित्यं भगं वक्षीत्याह भगः प्रणेतर्भगसत्यरागो भगेमाधियमुदवदन्नः भगः प्रणो जनयगो विरश्वैर्भगः प्रणृविन्नृवन्तः स्याम उतेदानी भगवन्तः स्यामोत प्रवित्व उत मध्ये अङ्ग्राः कुतोदिता भगवन् सूर्यस्य वयं देवनागुं सुमतौ स्याम भग एव भगवागुन् अस्तु देवास्तेन वयं भगवन्तः स्याम तं त्वा भग सर्व इज्जो हवीमि स नो भग पूरयेता भवेह समद्वरायोषजो नमन्तदधिग्रावे वसुचये पदाय अर्वाचीनं वसुविदं भगन्नो रतमिवाश्वावाजिन आवहन्तु अश्वावती गोमतीर्न उषासो वीरवतीः सदमुच्चन्तु भद्राः घृतं दुहाना विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदा नः व्योमा आग्ने भागिनगुं सन्तमता भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु ॐ शान्ति शान्ति शान्तिः प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विनाः प्रातर्भगं पूषणं ब्रह्मणस्पतिं
प्रातः सोमं मुतरुद्रकुम्भुवेम प्रातर्जितं भगमुग्रकुम्भुवेम वयं पुत्रमदितेर्यो विधर्ता आर्तश्चित्यं मन्यमानस्तुरश्चिद्राजा चित्यं भगं वक्षीत्याह भगप्रणेतर्भगसत्यरादो भगेमाधियमुदवदन्नः भगप्रणो जनयगो विरश्वैर्भगप्रणृविन्नृवन्तः स्याम उतेदानी भगवन्तः स्यामोत प्रवित्व उत मध्ये अङ्गाः कुतोदिता मघवन् सूर्यस्य वयं देवनागुं सुमतौ स्याम भग एव भगवागुम् अस्तु देवास्तेन वयं भगवन्तः स्याम तं त्वा भग सर्व इज्जो हवीमिसनो भग पूरयेता भवेह समद्वरायोषचो नमन्तदधिग्रावे वसुचये पदाय अर्वाचीनं वसुविदं भगन्नो रतमिवाश्वावाचिन आवहन्तु अश्वावती गोमतीर्न उषासो वीरवतीः सदमुच्चन्तु भद्राः घृतं दुहाना विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदा नः व्योमा आग्ने भागिनगुं सन्तमता भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु ॐ शान्ति शान्ति शान्तिः प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विनाः प्रातर्भगं पूषणं ब्रह्मणस्पतिं प्रातः सोमं मुतरुद्रकुम्भुवेम प्रातर्जितं भगमुग्रकुम्भुवेम वयं पुत्रमदितेर्यो विधर्ता आर्तश्चित्यं मन्यमानस्तुरश्चिद्राजा चित्यं भगं वक्षीत्याह भगप्रणेतर्भगसत्यरादो भगेमाधियमुदवदन्नः भगप्रणो जनयगो विरश्वैर्भगप्रणृविन्नृवन्तः स्याम उतेदानी भगवन्तः स्यामोत प्रवित्व उत मध्ये अङ्गाः कुतोदिता मघवन् सूर्यस्य वयं देवनागुं सुमतौ स्याम भग एव भगवागुम् अस्तु देवास्तेन वयं भगवन्तः स्याम तं त्वा भग सर्व इज्जो हवीमिसनो भग पूरयेता भवेह समद्वरायोषचो नमन्तदधिग्रावे वसुचये पदाय अर्वाचीनं वसुविदं भगन्नो रतमिवाश्वावाचिन आवहन्तु अश्वावती गोमतीर्न उषासो वीरवतीः सदमुच्चन्तु भद्राः घृतं दुहाना विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदा नः व्योमा आग्ने भागिनगुं सन्तमता भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु